तदाश्रयत्वेन कर्तुरेव कर्मसंज्ञा स्यात् विकृत्यागे कर्मसंज्ञा न स्यात् अपि च कस्य कर्मसंज्ञा स्यात् विकृत्यागे विकृत्याश्रयस्य कर्तुलादेः कर्मसंज्ञा न स्यात् एवं सकर्मकत्व अकर्मकत्व विभागमपि विच्छिद्येत अतः उच्छिद्येत अतः लौकिकं फलत्वं स्वीकर्तुं न शक्यते अत्र पारिभाषिकं लोकप्रसिद्धं वा व्यापारं फलं स्वीकर्तुं न शक्यते अतः विद्यते इत्युक्ते फलमित्युक्ते स्वर्गः यागस्य फलं स्वर्गः सः फलत्वेन स्वीकर्तुं न शक्यते तदाश्रयेण भवति यजमानः व्यापारस्य फलमित्युक्ते व्यापारजन्यविद्यते परं व्यापारेण किं प्रयोजनं यद्यपि विक्लिप्तिः जन्यते तद्वत् विक्लिप्तिः जन्यते परन्तु तत्र प्रयोजनं किं परिणश्यति विक्लिप्तिः एव प्रयोजनं भोजनं तत्र यथा वर्गकामयजेन्द्र इत्यतः किं फलमुद्दिश्य यागः क्रियते उत्पत्तिमुद्दिश्यतं तादृशं फलम् अतः फलपदेन पारिभाषिकं फलत्वम् अङ्गीकृतं तत्फलत्वं विकृत्यादि इति उच्यते विकृत्यादि अकार लकार इकार स्वरवर्णः विकृत्य संयोगः सामान्यतः सर्वे तथा च फललक्षणं तत्र प्रत्ययसमव्यव्याहारे तद्धात्वविशेषणत्वे सति तद्धात्वतत्त्वम् इति फलति चैत्रः तण्डुलं पचति इत्यत्र लक्षणसमन्वयः तद्धातुः रजधातुः तद्धात्वतः विकृत्यः फलव्यापारः तत्र विशेषणं विकृतिः तद्धात्वत्वोऽपि अतः विकृतेः फलं तदाश्रयः तण्डुलः विकृतिः फलं तदाश्रयः तण्डुलः तस्य विशेषणं सति अग्रे उच्यते चैत्रः तण्डुलं पचति इत्यत्र समन्वयः तद्धात्वविशेषणत्वं च तद्धात्वविशेषणत्वं च कर्मप्रत्ययसमव्यव्याहारे असमव्यव्याहारे तद्धात्वविशेषणत्वे सति तद्धात्वत्वं चैत्रतण्डुलं पचति इत्यत्र कर्मप्रत्ययसमव्यव्याहारः वर्तते लक्षणसमन्वयः जातः तद्धात्वविशेषणत्वं च तद्धात्वनिष्ठविशेष्यतानिरूपिणप्रकारतावत्वं तथा च परिष्कृतं लक्षणं युक्तं फलति कर्मप्रत्ययसमव्यव्याहारे तद्धात्वनिष्ठविशेष्यता निरूपितप्रकारतावत्वे सति तद्धात्वत्वमिति पचति इत्यादौ तद्धात्वर्थः व्यापारनिष्ठविशेषता निरूपितप्रकारतावत्वं व्यापारत्वे अस्ति विकृतौ प्रकारता विकृतिः व्यापारे व्यापारत्वमपि भासते व्यापारत्वमपि व्यापारे व्यापारत्वं प्रकारतया व्यापारं स्वरूपेण भासते व्यापारत्वेन व्यापारस्य विशेषता निरूपितप्रकारतास्य व्यापारत्वेन अक्षतत्वात् व्यापारत्वस्यापि फलत्वं स्यात्
द्रवित अनवच्छेदके द्रवितावच्छेदकत्वं व्यापारस्य धर्तावच्छेदकत्वं व्यापारस्य द्रवितावच्छेदकत्वात् द्रवितावच्छेदकत्व अनाक्रान्तिप्रकारकः तदानीं फलस्य साक्षात् प्रकाशं भवति द्रवितावच्छेदकस्यापि प्रकारः द्रवितावच्छेदकत्व अनाक्रान्तिप्रकारकः सर्वत्र अनुकूलत्वसम्बन्धः क्वचित् तद्धात्मनिष्ठं विशेषता निरूपितपदार्थात्मके सति इति धर्म अस्ति चेत् लक्षणमित्तं भवति कर्मप्रत्ययसमव्यव्याहारे तद्धात्मकत्वं फलत्वम् इत्येव लक्षणं स्वीक्रियते चेत् चैत्रः तण्डुलं भजति तत्र चैत्रस्यापि फलाश्रयत्वात्मसंज्ञा स्यात् अतः तद्धात्मकत्वात् व्यापारस्यापि फलत्वात् कर्तुः अपि कर्मसंज्ञा स्यात् अतः कर्तुः कर्मसंज्ञायाः आपादनं कर्तुं न शक्यते परया कर्तृसंज्ञायाः आपादनं भवति व्यापारे अधिप्रसक्तिः तावदेव अतः प्रथमसत्यम् इदानीं तस्मिन् लक्षणे उभयत्रापि तत्त्वमस्ति कर्मप्रत्ययसमव्यव्याहारे तात्पर्यनिष्ठविशेषतानिरूपितप्रकारतावत्ते सति तात्पर्यम् इति लक्षणं तथा च पश्चिमो भावति इत्यत्र भावनारूपव्यापारस्य मृगस्य व्यापाराश्रयस्य मृगस्य कर्मसंज्ञा स्यात् तदा धात्वन्तः धातुः वृषधात्वन्तः दर्शनानुकूलव्यापारः तन्निष्ठविशेष्यतः दर्शनरूपव्यापारनिष्ठाविशेष्यता तन्निरूपिता प्रकारता भावनानुकूलव्यापारनिष्ठा प्रकारता सा धाकर्तव्ये वृषधात्वन्तः धाकर्तव्ये इति कृत्वा तदाश्रयत्वेन मृगस्य कर्मसंज्ञा स्यात् अतः तत्र मृगस्य दर्शनं प्रति भावनस्यापि फलत्वात् मृगस्य कर्मसंज्ञावारणाय तद्धातुः वर्तते तद्धातुः इति दक्षिणे तद्धात्वर्थ इत्यादि निवेश्यते चेत् अत्र दोषः नास्ति इदानीम् अत्र पश्चिमो भवति इत्यत्र भावनस्य दर्शने अन्वयात् प्रागेव मृगस्य भावक्रियायाम् अन्तर्गतात् अन्वयं भावधातुरूपिता व्यापाराश्रयत्वेन कर्तुः मृगस्य कर्तसंज्ञाय सिद्धा कर्तसंज्ञाय इदानीं कर्मसंज्ञा न प्राप्नोति अतः मृगस्य कर्मसंज्ञावारणाय अन्तरङ्गत्वात् फलत्वात् कर्मसंज्ञया कर्मसंज्ञायाः आधारः तत्र द्वितीया विभक्तिः न भवति अतः तद्वारणाय तत्फलं नापेक्षते इति चेत् अन्तरङ्गादपि प्रधानकार्यं फलवत् इति हेतुपरिचयसूत्रे भाष्यकारैः सिद्धान्तदत्तात् प्रकृते दर्शनरूपक्रियायाः एव प्राधान्यात् अत्र अन्तरङ्गत्वात् मृगस्य कर्तसंज्ञा कर्मसंज्ञया
गतिवृत्तिप्रत्यवसानान्तशब्दकर्मात्मकप्राणानान्तसूत्रस्य नियमार्थत्वं समर्थ्यते। तथा हि अन्यन्तावस्थायां कर्तुः निन्दावस्थायां कर्मसंज्ञा स्यात् इति अस्य सूत्रस्य अर्थः। चैत्रः ग्रामं गच्छति। उत्तरदेशसंयोगानुकूलव्यापारः बहुधात्मकः संयोगः ग्रामे वर्तते। अतः ग्रामस्य संयोगः फलं तत्फलं ग्रामे वर्तते। अतः फलाश्रयत्वात् ग्रामस्य कर्मसंज्ञा। गमजातः निचि उत्तरदेशसंयोगानुकूलव्यापारानुकूलव्यापारः गमयते अर्थः। अतः अन्यन्तावस्थायां यः चैत्रः तस्य अन्यन्तावस्थायां यः कर्ता चैत्रः तस्य अन्यन्तावस्थायाम् अनेन सूत्रेण कर्मसंज्ञा विधीयते। यद्यपि उत्तरदेशसंयोगानुकूलव्यापारानुकूलव्यापारः गमयते अर्थः तत्र उत्तरदेशसंयोगानुकूलव्यापारः अन्तर्भूतः। अतः तस्य अन्तर्गतत्वात् तदाश्रयस्य प्रयोज्यस्य उत्तरदेशसंयोगानुकूलव्यापारः तदनुकूलव्यापारः। अतः तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति। एवं कर्मसंज्ञायां सिद्धाय गतिवृत्तिः इति सूत्रं नियमार्थं भवति। अन्यन्तावस्थायां यदि कर्तुः अन्यन्तावस्थायां कर्मसंज्ञा तर्हि गत्यार्थानां योगे एव तेन राजयति ओदनं देवदत्तेन इत्यर्थः। कर्तुः कर्मसंज्ञा प्रयोजकर्तुः कर्मसंज्ञा न भवति। यद्यपि उत्तरदेशसंयोगानुकूलव्यापारानुकूलव्यापारे उत्तरदेशसंयोगानुकूलव्यापारः अन्तरङ्गः वर्तते। अतः तदाश्रयस्य प्रयोज्यस्य कर्तृसंज्ञां प्राप्नोति। कर्तृसंज्ञायां प्राप्ताय विद्यर्थं गतिवृत्तिप्रत्यवसानान्तशब्दकर्मात्मकानां इति सूत्रं विद्यर्थं भवति। एवं विद्यर्थत्वे सिद्धे भाष्यकारैः तस्य सूत्रस्य अन्तर्कार्ये प्रधानकार्ये फलवत् इति स्वीकृत्य नियमार्थत्वम् इदानीं भज्यते। अतः अत्र पश्यमोद्धावति इति वाक्ये प्रधानक्रियायाः एव प्रधानक्रिया दृश्यविरुक्तक्रिया वर्तते। अतः तस्यैव प्राधान्यात् मृगस्य कर्मसंज्ञा कर्मसंज्ञां प्राप्नोति। तद्कारणाय तत् फलं तले निवेशनीयम् इति। इदानीं कर्मप्रत्यय असमभिप्रायाः तद्धात्मकप्रत्ययेन दर्शिताः। अन्तरकार्ये प्रधानकार्ये फलवत् इत्यत्र गतिवृत्तिः उदाहरणं भवति। हेतुमनिचय इति सूत्रे च
प्रकृत्यर्थविरोधितकर्म ನಾವು ಬೇರೆ इदानीं रामयति इत्यत्र भागद्वयो अस्ति एव बहुधातुः गविधातुः निजत्वमपि धातुः तत् घटकीभूतकमुलपि धातुः अतः प्रकृत्यर्थविरोधितकर्मत्वं रामस्य निजत्वधातुर्थविरोधितकर्मत्वं तु प्रयत्नस्य इदानीं कर्मकर्तृत्वे असमभिव्याहारे इति मास्तु यतः सनाद्यन्ता धातवः सन्नधातुः सनाद्यन्त निजन्तः धातुः तथात्मकनिष्ठविशेषणानुरूपप्रकारकालत्वस्य तथात्मकत्वम् इत्येव लक्षणं भवति इदानीं तु तथान्तर्थत्वनिवेशनात् मृगस्य कर्मत्वम् इति चेत् चैत्रेण पक्वस्तण्डुलः इत्यत्र चैत्रस्य इदानीं कर्मसंज्ञा स्यात् विकृते कर्मसंज्ञा न स्यात् तथापि अत्र कर्मप्रवृत्तस्थले फलविशेषकशास्त्रबोधः स्वीक्रियते पक्वः नाम व्यापारजन्य विक्लिप्त्याश्रयः चैत्रकर्तृक व्यापाराश्रया भिन्ना व्यापारजन्यविक्लिप्त्याश्रया भिन्नः कन्वर्तते इति बोधः चैत्रनिष्ठ व्यापारजन्ययोज्य विक्लिप्त्याश्रया तत्र आधेयत्वम् आश्रयत्वं चैत्राश्रयकत्वम् आश्रयो निरुद्देशः इत्यर्थः खलु आश्रयः आश्रयपूर्व अर्थे अभेदेन प्रकृत्यर्थस्य अन्वयः चैत्राभिन्न आश्रयः आश्रयस्य च आधेयतासम्बन्धेन आश्रयाश्रयभावसम्बन्धेन व्यापारस्य प्रयोजकत्वसम्बन्धेन अत्र भूषणसारवतानुरोधेन आश्रयोवधिरुद्देश्यः इत्यस्ति कर्तृप्रत्ययार्थः आश्रयः तत्र प्रकृत्यर्थस्य अभेदेन अन्वयेन आश्रयस्य च व्यापारे अन्वयेन व्यापारस्य फले फलस्य च कर्मणि व्यापारः तन्निष्ठा विशेषता विकृतिनिष्ठा विशेषता तन्निरूपिता प्रकारता व्यापारः तद्धात्मकौ इति कृत्वा व्यापारे परिप्रसङ्गः व्यापारे इति अतः तद्वारणाय कर्मप्रत्ययः समभिव्याहारः इति वक्तव्यं प्रकृते कर्मप्रत्ययः समभिव्याहारः अस्ति इति कृत्वा दोषो नास्ति इदानीं चैत्रेण पक्वस्तण्डुलः इत्यत्र दोषवारणाय कर्मप्रत्ययः समभिव्याहारे इति उच्यते एवं मास्तु कर्तृप्रत्ययसमभिव्याहारे तद्धात्मकता इति एवं भवतु इति चेत् कर्मप्रत्ययभिन्ने सर्वत्रापि व्यापारमुख्यविशेषणशाब्दबोधः एव इष्टः तत्रैव फलमुख्यविशेषणशाब्दबोधः इष्टः यत्र कर्मप्रत्ययः प्रत्ययान्तः शब्दः वर्तते व्यापारमुख्यविशेषणशाब्दबोधः एव दीक्षितस्य मते तथैव अतः कर्मप्रत्ययः समभिव्याहारे एवं फललक्षणम् उक्त्वा
व्यापारः विशेष्य अन्वयः न भूयते तत्र किं वक्तव्यं चेत् विद्युत् आश्रयकः विद्युत्यनुकूलव्यापारः तत्प्रयोज्य विद्युत्यनुकूलव्यापाराश्रय द्विधा विद्युत्येः स्थानं स्वीकर्तव्यम् व्यापारः फलप्रयोजकक्रियात्मकं व्यापारत्वम् इति व्यापारलक्षणं यदि उच्यते तर्हि आत्माश्रयदोषः लक्षणे क्रियात्मकसत्त्वात् अपि च दण्डेन पचति चैत्रः इत्यत्र दण्डस्यापि धातुपात्रव्यापाराश्रयत्वात् दण्डस्यापि कर्मसंज्ञा स्यात् व्यापाराश्रयत्वात् कर्मसंज्ञा स्यात् कर्मसंज्ञया करणसंज्ञायाः पाठः स्यात् अस्तु एकवारं करणसंज्ञा भवतु एकवारं कर्मसंज्ञा भवतु इति पर्याये आगणानादेका संज्ञा इति अधिकारे इमानि सूत्राणि सन्ति इति कृत्वा तत्र परत्वात् कर्मसंज्ञा एव स्यात् अतः फलप्रयोजक क्रियाश्रयत्वं व्यापारत्वम् इति वक्तुं न शक्यते क्रियाव्यापारः इति व्यापारलक्षणं भवति इति चेत् क्रिया नाम परिस्पन्दरूपा स्वीक्रियते भवति तिष्ठति पुत्रीयति इत्यादिषु इदानीं व्यापारः न स्यात् अतः अस्ति तिष्ठन्ति घटः अस्ति अतः साध्यत्वेन अभिधीयमान क्रियाव्यापारः इति व्यापारलक्षणं वर्तते साध्यत्वेन अभिधीयमान क्रिया व्यापारः इदानीं भवति तिष्ठति अस्ति इत्यादिषु साध्यत्वेन अभिधीयमान क्रिया वर्तते अतः तेषां व्यापारलक्षणं सिद्ध्यति क्रिया व्यापारलक्षणे क्रिया इति पदमस्ति क्रियते असौ इति व्युत्पत्त्या क्रियधातोः प्रत्यस्य च इत्यनेन कर्मणि शाप्रत्यये क्रिया इति शब्दः निष्पद्यते इदानीं क्रिया इति पदेन फलम् उच्यते अतः साध्यत्वेन अभिधीयमान क्रियाव्यापारः इति यदि स्वीक्रियते तर्हि फलस्यापि कर्मसंज्ञा स्यात् अतः भावनाविदा साध्यत्वेन अभिधीयमान व्यापारत्वं स्यात् अतः भावनाविदा साध्यत्वेन अभिधीयमान क्रिया व्यापारः इति वर्तते भावना इत्यनेन विकृत्यादे भवितुः विकृत्यादेः भावयोः भूत्कारादिरेव भावनाशब्देन विधीयते इति कृत्वा फलस्य व्यापारत्वं न भवति असत्त्वं यावत् सिद्धम् असिद्धं वा साध्यत्वेन विधीयते आश्रितक्रमरूपत्वा सा क्रिया इत्यभिधीयते इति प्रप्रहरीयते यावत् सिद्धम् इत्यस्य निष्पन्नमित्यर्थः असिद्धम् इत्यस्य अनिष्पन्नमित्यर्थः सिद्धम् इत्यस्य अपाक्षेत् असिद्धम् इत्यस्य पक्षति इति उदाहरणम् इदानीं प्रातिपदिकस्थलेपि यदि साध्यत्वेन विवक्षा क्रियते तदानीं तस्यापि धातुसंज्ञा भवति नाम तत्रापि क्रियात्वं वक्तुं शक्यते यदा व्याकरणस्य सूत्रं करोति इत्यत्र व्याकरणं सूत्रयति इति प्रातिपदिकस्यापि साध्यत्वेन
विवक्षा एवं पुत्रम् आत्मनः गच्छति क्रियते इत्यत्र असत्त्वभूता क्रिया भावना विधीयते यदा परिस्पन्दरूपाणां पचति भागः करोति वृत्तिः इत्यादिषु धात्वस्य समानरूपतया अवगमः कथं साध्यत्वरूपक्रिया तत्र भासते प्रमाणं किम् इति चेत् क्रियान्तराकाङ्क्षा अनाकाङ्क्षयोरेव तत्र प्रमाणत्वं तथापि क्रियान्तराकाङ्क्षा अनुतापतावच्छेदकं धर्मवत्वं साध्यक्रियात्वं तद्भिन्नत्वं सिद्धक्रियात्वं यत्र क्रियापते क्रियान्तराकाङ्क्षा न भवति तत्र साध्यरूपक्रियाश्रयते यदा पचति इत्युक्ते पुनः क्रियायाः आकाङ्क्षा न भवति अतः तत्र साध्यरूपक्रिया स्वीक्रियते पाकः इत्यत्र क्रियान्तराकाङ्क्षा भवति इति कृत्वा तत्र सिद्धरूपक्रिया आश्रयते प्रायः अञादिप्रत्ययैः भासमानाः क्रियाः सिद्धरूपक्रियाः क्रियान्तराकाङ्क्षा भवति रागः भवति वा अस्ति नास्ति भवति भविष्यति भविता क्रियान्तराकाङ्क्षायाः नियमेन सत्त्वम् अपाक्षी पचति इत्यादौ अस्ति नास्ति क्रियान्तराकाङ्क्षायाः भावः तयोः अतएव आख्यातेनैव आख्यातान्तेनैव कालक्रिया भवति आख्यातप्रवृत्त्या बोध्यमानक्रिया सैव तत्र तु मया प्रतिपाद्यमाना अत्र तु भावना पाकः इत्यत्र वै भावे खलु वेदान्तक्रिया भवति तत्र क्रियान्तराकाङ्क्षा अस्ति वा पाकः मया वै प्रतिपाद्यते क्रिया अस्ति तथा अत्र तावत् व्याकरणमध्ये तत्र पाकः समुदायेन एकं क्रिया भवति यतः विशिष्टशक्तेः उपगमः अपाक्षेति तत्र वृत्तिः नास्ति धातुनैव क्रिया प्रतिपाद्यते आख्यातेन कर्त्रादिः प्रतिपाद्यते अतः तत्र धातुः प्रतिपाद्यक्रिया पाकः इत्यत्र भयन्तरूपकृदन्तप्रतिपाद्यते तयोः योगः आत्मा अभिधीयमाना क्रिया असत्त्वक्रिया तदुक्तं भर्तृहरि हरिणा कारकान्वयिकावच्छेदक क्रियात्मकमेव धातुवाच्यक्रिया कारकान्वयः तत्रैव कारणः असत्त्वपूर्वो भावस्य किंपदेरविधीयते किंपदे इत्यत्र पद्यते अनेन अर्थः इति व्युत्पत्त्या पदशब्दः प्रत्ययपदः पिनः पदानि येभ्यः तैः पदैः धातुभिः इत्यर्थः यच्च धातुभिः असत्त्वभूतः लिङ्गसंज्ञाकारकान्वय अयोग्यः भावः व्यापारः भवति इदानीं तदेव पाकः इत्यादौ लिङ्गसंज्ञाकारकान्वये योग्यत्वमस्ति अस्तु नास्ति अपारः फलव्यापारयोः धातुः आश्रयते न स्मृताः यद्यपि आख्यात इत्यनेन धातुः अपि उच्यते आख्यातः प्रत्ययमात्रं फलव्यापारयोः धातुः आश्रयते न स्मृताः फलाश्रये व्यापाराश्रये च विना स्मृताः तत्र फलाश्रयः कर्म व्यापाराश्रयः कर्ता इति उच्यते एवं च कर्मकर्मणोः तिङः अर्थः तिङः कर्मकर्म अर्थौ भवति कर्मकर्मणि अर्थौ भवतः तिङः कर्मकर्मणि
अर्थो भवतः इत्यत्र किं मानं लक्षणया आक्षेपः प्रथमान्तपदात् वा इति द्विधा पूर्वपक्षः अत्र क्रियते लक्षणया इति भाट्टाः कथयन्ति फलं भागवतः व्यापारः आख्यातार्थः प्रत्ययार्थः अत्र लक्षणया कर्तृवृत्तिः भवति इति तेषाम् आशयः लक्षणस्वीकारे प्रमाणं किम् इति चेत् पचति इत्युक्ते कीदृग्विधः पचति इति प्रश्नस्य उपपत्तिः एव अत्र प्रमाणम् यतोहि धर्मज्ञानं विना धर्मज्ञानं विना धर्मविषयकबोधज्ञानमेव न सम्भवति अतः धर्मज्ञानाय धर्मविषयकबोधः अपेक्षितः अतः लक्षणया अत्र कर्तृवृत्तिः भवति इति तैः उक्ते सति लक्षणया बोधः कार्यते तदुपरि उच्यते लक्षण स्वीकारः अत्र मास्तु मानसोपस्थितिः भवति तद् मानसोपस्थितिः भवति तदानीं अत्र लक्षणस्वीकारस्य आवश्यकता नास्ति लाघवमस्ति अतः न हि शाब्दम् अशाब्देन अन्वयति इति न्यायेन अत्र कर्तृपस्थितिः न स्यात् तत् उपस्थितस्य प्राप्तबोधे मानं न स्यात् अपि च अपि च आज्ञाकारकसङ्ख्यायाः आज्ञाकारकर्तव्यन्वयः स्वीक्रियते इदानीं तत्रन्वयः न स्यात् यतोहि आज्ञाकर्ता न भवति इति अत्र संख्यायाः एतत् नामी भवति भाट्टाः नामी भवति एवं पाचकः इत्यत्र कर्तृवृत्तिः न स्यात् पचधातोः कर्तरि उल्लुप्रत्यये पाचकः इति रूपं पाचकः इत्यस्य विवरणं पचति यदि इदानीं पचति इत्यस्य कर्तृपस्थितिः न स्यात् तर्हि पाचकः इत्यत्रापि कर्तृपस्थितिः न स्यात् विवरणनिर्माणयोः समानार्थत्वात् इति विवृत्त्याः विवरणं पचति इति अतः लक्षणा एव अत्र अभ्युपगन्तव्या अत्र वृत्तिद्वया कल्पनगौरवमपि अस्ति प्राभाकरः कथयन्ति एवम् अपि च प्राभाकरः कथयन्ति आख्यातवाच्या भावना सा च भावना कर्तारम् आश्रयेण विना अनुपपन्ना सति तदपि न युज्यते वैयाकरणानां मध्ये आख्यातार्थकालस्य नार्थव्यापारे तेषां मध्ये भावनायां भावना शक्यार्थे कालस्य अन्वयः लक्ष्यार्थे संख्यायाः अतः भावना कर्तारम् आश्रयेण विना अनुपपन्ना सति कर्तारम् आक्षिपति इदानीं घटशब्दे उच्चारिते समवायसम्बन्धेन उपस्थितस्य आकाशस्यापि घटपदजन्यबोधे विषयत्वं स्यात् अतः
तद्वारणाय शब्दोपस्थितपदार्थस्यैव शाब्दे भानम् इति व्युत्पत्त्या सन्तोषः भवति। अतः तद्वारणाय एते किं क्रियते इत्युक्ते तत्र आक्षेपः कर्तृप्रतीतिः मास्तु कर्तृरूप अर्थस्य प्रतीतिः भवति। आक्षेपः एवं कर्तृ आक्षेपः कर्तृर्थस्य आक्षेपः एतत् व्युत्पत्ति विरोधः तत्र भवति कर्तृ आक्षेपः। इदानीं कर्तुः नाम तत्कर्तृरूप अर्थस्य कर्ता नाम अर्थः एव। घटस्य घटरूप अर्थस्य इत्युक्ते एव खलु। स्वरूपेण कर्तृत्व तत्र शब्देन उच्यते तत्त्वेन रूपेण तस्य उत्पत्तिः भवति। वस्तुतः यः कर्ता घटादि तस्यापि बोधः भवति। परन्तु इदानीं प्रश्नः कः इति चेत् शब्दादनुपस्थितार्थे शब्दोपस्थितार्थस्य अन्वयपूर्वं भवति। तथा स्वीक्रियते चेत् घटार्थं समवायसम्बन्धः घटरूपार्थेन समवायसम्बन्धेन उपस्थित आकाशेपि अन्वयपूर्वः स्यात् इति तद्वदेव आक्षेपलब्धस्यापि अन्वयपूर्वः इति वक्तव्यम्। शब्दानुपस्थितार्थवत् आक्षेपोपस्थितार्थस्यापि सनतिरिक्तस्य भिन्नस्य अर्थस्य अत्र वृत्तिद्वयं कल्पनीयमिति नास्ति अस्मिन् मते। अपि च आख्यातार्थसंख्यायाः आख्यातार्थकर्तरि अन्वयोऽपि भवति। आक्षेपार्थस्य उपस्थितिः आक्षेपलब्धे कर्तरि अन्वयः इति कथ्यते। आख्यातार्थः न भवति। आख्यातार्थः भावना आख्यातार्थे न अन्वयः। आख्यातार्थे अन्वयः। तर्हि तदुत्तरीत्या सामान्यविदर्शनसम्बन्धेन आख्यातार्थे तेषां मते तदेव सामान्यं तेषां मीमांसकः आख्यातार्थे एव अन्वयः परन्तु आश्रयतासम्बन्धेन न। तदापि सामानाधिकरण्येपि अधिकरणस्य तद् विशेषणीभूतस्य अधिकरणस्य शब्दादुपस्थितिरपेक्षिता वा इति कर्तुं आक्षेपः लभ्यते चेत् शब्दादुपस्थितस्यापि तावत् अङ्कोचः कर्तव्यः। आक्षेपलब्धः आक्षेपलब्धे कर्ता आक्षेपः लभ्यते तत्पक्षे अनुमानीयतया आक्षेपलब्धार्थे एवं प्रत्यये कर्तृपस्थितिः नाङ्गीकर्तव्या। प्रथमान्तपदेनैव कर्तृपस्थितिः भवति। चैत्रः पचति इत्यादि। एवं कर्माङ्गारस्थले तण्डुलः पच्यते इत्यर्थः तण्डुलशब्दादेव प्रथमोपस्थितिः भवति, कर्मोपस्थितिः भवति। अतः तदर्थम् आज्ञातस्य कर्मवाचकत्वं नाङ्गीकर्तव्यम् इति नैयायिकाः। तर्हि आज्ञातार्थस्य कर्तृकर्मवाचकत्वे प्रमाणम् इति चेत्
सिद्धान्ते अस्माकं पक्षे लक्कर्मणिकभावे व्याकरणकेभ्यः इति सूत्रमेव प्रमाणं। तथा हि लक्कर्मणिक इति एकं वाक्यं व्याकरणाभावे अकर्मण्येभ्यः इति वाक्यान्तरं। कर्तरिकृत् इति सूत्रात् उभयत्रापि कर्तरि इति अनुवर्तते। अत्र सूत्रे द्वितीयवाक्ये अकर्मण्येभ्यः इति उक्तत्वात् प्रथमवाक्ये सकर्मण्येभ्यः इति स्वीक्रियते। लस्य इति अधिक्रियते अत्रैव अस्ति। लः इति उच्चारणात्मक अकारसहितस्य जातौ एकवचनम्। एवञ्च लकाराः सकर्मण्येभ्यः कर्तरि कर्तव्यः। तत्र लकाराः इति लुप्तोत्तरः किन्तु लस्य इति सूत्राणां बोधात् अत्रापि प्रथमाविभक्तेकोचनमेव अन्यते। यस्य कस्य लुप् इत्यस्य स्थाने लट् अकारचित् अकार एवं लस्य इति सूत्रं जाते अकाराः एवं लकाराः सकर्मकेभ्यः कर्मणि कर्तव्यः स्युः कर्मकेभ्यः भावे कर्तव्यः इति अत्र कश्चन पूर्वपक्षः लकाराणां कर्तृवाचकत्वं लकाराणां कर्मवाचकत्वम् उक्तं न तु हिनः। अतः हिनः कर्तृत्वं कर्मत्वमेव भवतु इति चेत् हिन् प्रत्ययाः बहवः सन्ति। तत्र सर्वत्र शक्तिकल्पनापेक्षया तस्य स्थानित्वेन यः लकारः कल्पितः वर्तते तत्रैव शक्तिकल्पने लाभमस्ति इति एवं शक्तिं प्रकल्प्य लकाराः सकर्मकेभ्यः इति तत्र स्मरेत्। तत्त्वमेव शक्यतावच्छेदः इति इदानीम् अत्र लक्कर्मणिकभावे व्याकरणकेभ्यः इति सूत्रे कर्तृत्वकर्म इति यत् पदं लब्धं तत् कर्तृत्वपरं कर्मत्वपरं भवतु काहनम् इति पूर्वपक्षः। कर्तृत्वं कृतिरेव एवं कर्मत्वं फलमेव इति चेत् धातुतः एव व्यापाररूपार्थः फलरूपार्थः सिद्धे पुनः आख्याते कर्तृत्वकर्मत्व स्वीकारे प्रमाणं नास्ति। कर्तृत्वं धातुः कर्तृत्वं नाम व्याकरणमध्ये विद्युत्याज्यनुकूलव्यापारत्वेन रूपेण इति साधारणव्यापारस्य अनुकूलत्वं तत्र फलानुकूलं तत्र तदतिरिक्तः इति भावना वा आच्छादकर्तयोः धातुना तावत् तत्साधारण कृतिसाधारणव्यापारत्वेन रूपेण धातोः व्यापारः मण्डलमिश्रणं मते नैयायिकमतेव विद्युत्यनुकूलव्यापारानुकूल प्रतिमांश्चैत्रः इति बोधः चैत्रः अग्रे आचार्य अतएव प्राचीनमते नाम दीक्षितादीनां मते आश्रयमात्रमर्थः व्यापारस्य धातुतः एव लाभसम्भवः व्यापाराश्रयः आश्रयस्य धातुः अनन्यलब्धो शब्दार्थः इति न्यायेन व्यापारस्य धातुतः एव लाभसम्भवः आश्रयमात्रं कर्तृप्रत्ययार्थः नवीनमते तावत् व्यापाराश्रये नवीनं नागेशभट्टमते तावत् कर्तृत्वशक्तिरेव कर्तृप्रत्ययार्थः सा च कर्तृत्वशक्तिः
धात्वर्थव्यापाराश्रय समानाधिकरणं व्यापारः आश्रयः एव कर्ता इति नार्थं कर्तृत्वशक्तिमान् कर्ता अतः चैत्रेण गच्छते इत्यादौ चैत्रकर्तृ अथवा कर्तृचैत्रविशिष्टः व्यापारः इति नागेशभट्टमपि नवीनमपि तावत् व्यापाराश्रयः कर्ता इति न व्यापाराश्रय समानाधिकरणा कर्तृत्वशक्ति व्यापाराश्रये वर्तमानः कर्तृत्वशक्तिप्रकारः एव अतिरिक्तः प्रत्ययः यतः कर्तरि यथा कर्तृकरणयोः तृतीया इति अनुशासनस्वरसाधौ मानस्येन तत्र कर्तृविषयकः एव दोषः न अव्यापाराश्रयविषयकः सर्वत्र तथैव कर्मणि विद्या इत्युक्ते गण्डूलं पठति इत्यत्र कर्मत्वशक्तिमदभिन्न गण्डूलविशिष्टः पाकः इति तत्र व्यापारस्य प्रकारः अतः तत्समानं मन्दूषायां तथैव उच्यते सा च शक्तिः फलाश्रयत्वसमानाधिकरणा तत्र शास्त्रेण शक्तिः ज्ञाप्यते संज्ञा न क्रियते संज्ञापि भवति कर्तृत्वशक्तिः करणत्वशक्तिः यथा सामर्थ्यं साधनं विभवरिणापि तत्र स्वाश्रये समवेतानां तद्वदेव आश्रयान्तरे क्रियादात्मनिष्ठत्वं साधनं सामर्थ्यं साधनं विदुः तदेव साधनं कर्तृत्वशक्तिः सामर्थ्यं तदेव प्राचीनमध्ये तावत् व्यापारसिद्धान्तः एव आश्रयमात्रम् इति कर्मणि क्रिया तर्हि कर्मत्वशक्तिमन्त्रिक्रिया तथैव कर्मरूप अर्थे फलसमानाधिकरणा कर्मत्वशक्तिः इति नास्ति तथा तत्तु नैयायिकवासनया उच्यते क्रियाजन्यफलशालित्वमपि कर्मत्वशक्तिः अस्ति इति सा शाब्दबोधे अतएव गण्डूलकर्मकः चैत्रकर्तृकः बाणकरणकः इत्यादिक्रमेणैव वैकुण्ठमधितिष्ठति भवति वैकुण्ठकर्मकः वैकुण्ठकर्मकमधिष्ठानः इत्येव तत्र वैकुण्ठ आधारकः इति वदामः क्वचित् आधारे फलाश्रये सर्वत्र एकरूपेण कर्मणि विद्या इत्यनुशासनफलाशास्त्रं मण्डलमिश्रविद्या मण्डलमिश्रणं मध्ये फलमानः धातवः भावनावाक्यार्थः इदानीं यदि भावना वाक्यार्थः तर्हि कृतामपि कर्मवाच्यत्वं न स्यात् कुतः इति चेत् कर्तरित्वम् इति लक्कर्मजभावे आकर्मकेभ्यः इत्यनेन तुल्ययोगक्षेम तथा हि अलब्धलाभः योगः लब्धस्य रक्षणं क्षेमम् इति लक्कर्मजभावे आकर्मकेभ्यः इति सूत्रे कर्तरि इति सूत्रात् कर्तरि इति अनुमतः कर्तरित्वम् इति सूत्रे कर्तृपदं यदि धर्मे वाचकं तर्हि लक्कर्मजभावे आकर्मकेभ्यः इति सूत्रे धर्मेवाचकत्वं स्वीकर्तव्यम् अर्थात् आरक्षणः यदि लक्कर्मजभावे आकर्मकेभ्यः इति सूत्रे धर्मपदं कर्तृपदं तर्हि कर्तरित्वम् इति सूत्रे धर्मपदं
तत्र पदं स्वीकर्तव्यम् शक्त्या व्यापाराशयरूपार्थः योगः लब्धः अस्ति तस्य रक्षणरूपं क्षेमं कर्तरित्वम् इत्यत्र आश्रियते अतः ततः अनुवर्तनं कर्तृपदं लक्तव्यभावे चाकर्मकेभ्यः इत्यत्रापि धर्मीपदमेव भवति भवन्ति अत्र अर्पणं तु अग्रिमसूत्रे सम्बन्धमात्रेण धर्मवाचकत्वं यदि लक्तव्यभावे चाकर्मकेभ्यः इति सूत्रे धर्मपदं स्वीक्रियते सः योगः तर्हि कर्तरित्वम् इत्यत्रापि धर्मपदं स्वीकर्तव्यं कर्तरित्वम् इत्यत्र क्षेमं लक्तपणे इत्यत्र योगः इति आश्रयणे बीजार्थः अस्तु अस्माभिः तावता अर्थादिकारणसिद्ध्यौ उक्तं शब्दादिकारोऽपि वर्तते अतः कर्तरित्वम् इति सूत्रे कर्तृपदं धर्मवाचकं भवति ततः यदनुवृत्तं कर्तृपणे इत्यत्र तत्र धर्मवाचकत्वं भवति उदाहरणं यथा प्रथमानिर्दिष्टं समासोपलब्धम् इति सूत्रे समासपदं समासविधायकशास्त्रपदं ततः अनुवृत्तम् एकविभक्तौ चातुर्निपाते इति सूत्रे समासपदं विग्रहवाक्यपदम् एवम् आश्रितम् इति चेत् इदानीं तिङ्स्थले लकारेण कर्तुः अवाचकत्वे वचमानः इत्यादौ लकारे कृतप्रत्यये कर्तुः वाचकत्वं न स्यात् इति विधानात् तत्र धर्मवाचकत्वं भवतु इति चेत् अयं शान्तप्रत्ययः लकारस्य स्थाने कृतः इति कृत्वा स्थान्यर्थेनैव शान्तजातिना नैराकाङ्क्ष्या तथा अन्वयो भवितुं न शक्यते तत्र कथञ्चित् वक्तुं शक्यते कर्तरित्वम् इति विशेषांशः लस्थानिकत्वेपि नैराकाङ्क्ष्यात् इति उच्यते स्थान्यर्थेन शान्तजातिना नैराकाङ्क्ष्यात् पच्यमानः कर्मणि कर्मत्वार्थकत्वे इदानीं सूत्रे कर्मपदं कर्मत्वपदं व्याख्यातं तथा च कर्मत्वे लस्य कर्मत्वार्थकत्वं तत्स्थानिकस्य शानकः कर्मणि लकारस्य स्थाने तस्यापि कर्मत्वबोधकत्वं स्यात् पच्यमानः कर्तरित्वं नास्ति तत्र तु कर्तरित्वम् इति समाधानं तत्र तु कर्तरित्वं पुनः पच्यमानस्तण्डुलः इत्यत्र आककर्ता तण्डुलः इति तत्र स्थान्यर्थेनैव स्थानिनः कर्मत्वार्थकत्वं पुनः क्वचित् भेदेनैवापि अन्यः भवति चित्तेन नामार्थयोः भेदेनापि अन्यः स्वीक्रियताम्
भेदेन इति मिश्रणम् इदानीं खण्डदेवमतं इति उक्त्वा खण्डदेवमतं फलमात्रं दातव्यः आख्यातार्थः कर्ता किन्तु प्रधानतया आख्यातेन भावना एव बोध्यते आक्षेपार्थः लक्षणेन कर्तृपस्थितिः तत्र भवति अत्र वैयाकरणैः उच्यते कर्तृ प्रधानतया कर्तृपस्थितिः एव भवति व्यापारोपस्थितिः गौणतया भवति यतोहि आकृत्यधिकरणे तैः मीमांसकानां जातौ शक्तिः जातिशक्तिवादिनां मीमांसकाः तत्र घटपदस्य घटत्वरूपजातो शक्तिः घटमानयात् इत्युक्ते घटरूपव्यक्तेः प्राधान्यात् आनयनं तत्र सम्भवति तद्वत् प्रकृतेः प्रधानतया कर्ता एव आख्यातेन भवतु इति वैयाकरणैः उच्यते तदुपरि ते पुनः कथयन्ति पचति इत्यस्य विवरणं पाकं करोति इति पाकम् इत्यस्य विवरणं पचधातोः विवरणं पाकमिति ति इत्यस्य विवरणं करोति करोति यत्नार्थकः अतः ति इत्यनेन आख्यातेन व्यापारः एव बोध्यते तत्र अस्माभिः वैयाकरणेन समाधानं क्रियते पचति इत्यस्य विवरणं पाकं करोति इत्येव पाकम् इत्यस्य विवरणं पच इत्यस्य विवरणं पाकम् एव कुरु करोति इत्यत्र ति इत्यस्य विवरणं पचति इत्यत्र ति इत्यस्य विवरणं करोति इत्यत्र विद्यमानं ति इति एतदुपरि पुनः ते शङ्कां उद्भावयन्ति पाकं करोति इत्यत्र गुरुधातुः यत्नार्थकः ति इति तात्पर्यग्राहकः ति इति तात्पर्यग्राहकः यदा पाकः इत्युक्ते गुरु इत्यत्र तात्पर्यग्राहकः एवं पाकम् इत्यत्र अशाब्दः कर्म यथा वर्तते तद्वत् अशाब्दं कर्म वर्तते तद्वत् इति इत्यपि तथैव तद् वैयाकरणानां मध्ये वक्तुं शक्यते गुरु इति तात्पर्यतः पचधातुनेव फलं व्यापारस्य बोध्यते पचधातुना बोध्यमानः व्यापारस्य गुरु इति तात्पर्यग्राहको भवति अतः फलव्यापारयोरेव धातुः कर्ता कर्म च विनक्तौ इति उक्त्वा पुनरेकवारं लघुः आदारं नमस्ते।